ಗಮನಿಸಿ ಕಲಿಕೆಗಾಗಿ ಶ್ಲೋಕವನ್ನು ಬಿಡಿಸಿ ಕೊಡಲಾಗಿದೆ ನಾರಾಯಣಿಯಂ ಯೋಗಾಭ್ಯಾಸ ಯಥಾ ಯೋಗ ಸಿದ್ಧಿ ಶ್ಲೋಕ ಒಂದು ಕಲಿಯ ಮಮಕು ಸ್ಪಷ್ಟಮಷ್ಟವಿಧ ಸ್ಪಷ್ಟಚರ್ಯ पुष्टयाशुतव तुष्टिमाप्नुया कल्यतां मम कुरुष्व कल्यतां मम कुरुष्व कल्यते भवदुपासनं यया कल्यते भवदुपासनं यया स्पष्ट ष्टमष्टविधयोगचर्यया स्पष्टमष्टविधयोगचर्यया पुष्टयाषु तव तुष्टिमाप्नुया पुष्टयाशु तव तुष्टिमाप्नुया श्लोक ए ब्रह्मचर्य दृढतादिभिर्यमैः आप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः ब्रह्मचर्य ब्रह्मचर्य दृढतादिभिर्यमैः आप्लवादि पाविताः आप्लवादि पाविताः कुर्महे दृढममी सुखासनम् कुर्महे दृढममी सुखासनम्

तारमन्तरनुचिन्त्य सन्ततम् प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्य आस्महे भवदुपासनोन्मुखाः तारमन्तरनुचिन्त्य सन्ततं तारमन्तरनुचिन्त्य सन्ततम् निर्मलाः प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्य इन्द्रियाणि विषयादथापहृत्य आस्महे भवदुपासनोन्मुखाः आस्महे भवदुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतो धारयेम धिषणा मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः अस्फुटे वपुषिते प्रयत्नतो अस्फुटे वपुषिते प्रयत्नतो धारयेम धिषणां मुहुर्मुहुः धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रतां तेन भक् रसमन्तरार्द्रतां उद्वहेम भवदङ्घ्रिचिन्तकाः उद्वहेम भवदङ्घ्रिचिन्तकाः श्लोक ऐदु विस्फुटावयवभेद सुन्दरं त्वद्वपुस्सुचिरशीलनावशात् श्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः विस्फुटावयवभेदसुन्दरं विस्फुटावयवभेदसुन्दरं त्वद्वपुस्सुचिरशीलनावशात् त्वद्वस्सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यानयोगनिरतास्त्वदाश्रयाः श्लोक आरु ध्यायतां सकलमूर्तिमीदृशी उन्मिषन्मधुरता हृतात्मना सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयितेव भासते ध्यायतां सकलमूर्तिमीदृशी ध्याताम सकल मूर्तिमीदी उन्मिष् मधुरता हृतात्मना मुन्मशन्धुरता हृतात्मना सातर ब्रह्म मयितेव भासते ब्रह्मरूपमयितेव भासते श्लोकयोु तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभे महि च धारणादिकम् तत्समास्वदनरूपिणीं स्थितिं तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आश्रिताः पुनरतः परिच्युतौ आरभे महिच धारणादिकम् आरभे महिच धारणादिकम् श्लोक एण्टु इत्थमभ्यसननिर्भरोलसत् त्वत्परात्मसुख कल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरीमशुक नारदादिवत् इत्थमभ्यसन निर्भरोलसत् इत्थमभ्यसन निर्भरोलसत् मुक्तभक्तकुलमौलितां गताः मुक्तभक्तकुलमौलितां गताः सञ्चरे मशुक नारदादिवत् सञ्चरे मशुक नारदादिवत् श्लोकओम्बत् त्वत्समाधिविजयेतु यः पुनः मंक्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यजसुषुन्नयाशनैः त्वत्समाधिविजयेतु यः पुनः त्वत्समाधिविजयेतु यः पुनः मंशुमोक्षरसिकः क्रमेण वा मंक्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः योगवश्यमनिलं षडाश्रयैः उन्नयत्यजसु शुनयाशनैः उन्नयत्यजसु शुम्नयाशनैः श्लोक अस्तु लिङ्गदेहमपि सन्त्यजन्नथो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकेतुमूर्धतः सार्धमेव करणैर्निरीयते लिङ्गदेहमपि सन्त्यजन्नथो लिङ्गदेहमपि सन्त्यजन्नतो लीयते त्वयि परे निराग्रहः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोक कुतुके सार्धमेव करणैर्निरीयते सार्धमेव करणैर्निरीयते श्लोक अन्नद् अग्निवासरवलर्षपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितो प्रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते अग्निवासरवलर्क्षपक्षगैः अग्निवासरवलर्क्षपक्षगैः उत्तरायणजुषा च दैवतैः उत्तरायण च दैवतैः प्रापितोरविपदं भवत्परो प्रापितोरविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते मोदवान् ध्रुवपदान्तमीयते श्लोक अन्यड आस्थितोथमह रालये यदा शेषवक्त्रदहनो स्मनार्ज्यते ईयते भवदुपाश्च तदा वेधसः पदमतः पुरैव वा आस्थितोथमः रालये यदा आस्थितोथमः रालये यदा शेषवक्त्रदहनो स्मनार्ध्यते ई यते भवदु पाश्रयस्तदा ई यते भवदु पाश्रयस्तदा वेद स पदमतफ कुरैवा वेद स पदमतफ कुरैवा श्लोक मुरु तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलययेति मुक्ततां स्वेच्छया खलु पुरापि मुच्यते संविभीत्य जगदण्डमोजसा तत्र वा तव पदेथवा वसन् तत्र वा तव पदेऽथवा वसन् कृतप्रलययेति मुक्ततां प्राकृतप्रलययेति मुक्ततां स्वेच्छया खलु पुरापि मुच्यते स्वेच्छया खलु पुरापि मुच्यते संविभीद्य जगदण्डमोजसा मोजसा जगदण्डमोजसा श्लोक मोजसा तस्य च क्षितिपयो महो महोनिलत् यो महत्प्रकृतिसप्तकाहृतिः तत्तदात्मकतया विशंसुख याति ते पदमनाहृतं विभो तस्य चक्षितिपयो महोनिलत् तस्य चक्षितिपयो महोनिलत् यो महत्प्रकृतिसप्त तकाहृति हि यो महा प्रकृति सप्तकाहृति हि तत्दात्मक तया विशंसुखी तत्दात्मक तया विशंसुखी यातिते पदमनाहृतम विभो यातिते पदमनाहृतम विभो श्लोक 15 अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मकभवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् अर्चिरादिगतिमीदृशीं व्रजन् अर्चिरादिगतिमीदृशीं व्रजन् विक्ष्युतिं न भजते जगत्पते विक्षुतिं न भजते जगत्पते सच्चिदात्मकभवद्गुणोदयान् सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् उच्चरन्तमनिलेश पाहि माम् ಮುಕ್ತಾಯ ಅರ್ಥನೆ ಶ್ರೀ ಕೃಷ್ಣ ಗೋವಿಂದ ಹರೇ ಮುರಾರಿ ಶ್ರೀನಾಥ ನಾರಾಯಣ ವಾಸುದೇವ ಶ್ರೀಕೃಷ್ಣ ಗೋವಿಂದ ಹರೇ ಮುರಾರಿ ಶ್ರೀನಾಥ ನಾರಾಯಣ ವಾಸುದೇವ ಶ್ರೀಕೃಷ್ಣ ಗೋವಿಂದ ಹರೇ ಮುರಾರಿ ಶ್ರೀನಾಥ ನಾರಾಯಣ ವಾಸುದೇವ ಗೋಪಿಕಾ ಜೀವನ ಸ್ಮರಣ